नमो नमः। अहमस्मि डॉक्टर शुभेन्दु पाठक, अंशकालिक सहायक प्राचार्य दर्शन, पूर्णिमा राम प्रताप संस्कृत महाविद्यालय बेगनी दरभंगा। शास्त्री कक्षायाः दर्शनशास्त्रे अज्ञानस्य बंधन कारणत्वम् जीवो ज्ञान वशगो भूत्वा बंधनम आपद्यते स भूयो भूयो जायते म्रियते च अज्ञान नाशम अंतरेण जन्म मृत्यु बंधनाद नहीं मुच्यते जीवः। दर्शनेषु मोक्षस्य जीवन लक्षणत्वम् मानव जीवनस्य उत्कृष्टतमः पुरुषार्थो मोक्षो मतः। मोक्षो मुक्तिर्निर्वाणं वा जीवनस्य परमं लक्ष्यम्। मोक्षो हि ज्ञानेन उपलीयते न च कर्मणा। कर्म फलोत्पादकत्वात् ध्येयमस्ति अविद्या कामस्य कारणम्। यदा विद्याग्निना कर्मबीजानि दह्यन्ते तदा मोक्षोऽधिगम्यते। शंकराचार्यो ब्रवीति ज्ञानं विना न मोक्षः इति। ज्ञानाग्निना सर्वकर्मणा विनाशे आत्म साक्षात्कारे च मोक्षमाप्तिः संजायते। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। गीता में ऐसा ही भगवान कृष्ण कहे। भिद्यते हृदय ग्रंथिस् छिद्यन्ते सर्व संशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे। वेदांत सार में दर्शनानां स्वतंत्र अस्तित्वम् भारतीय दर्शनानां बहूनि वैशिष्ट्यानि उपलभ्यन्ते। पाश्चात्य दर्शन शास्त्राणि राजनीति शास्त्र, धर्मशास्त्र, समाजशास्त्र, आचार शास्त्रदीनां अंगरूपेण समुद्भूतानि वर्तन्ते। परं भारतीय दर्शनानां समुदयो वैदिक कालाद आरभ्य स्वतंत्र चिंतन रूपेण अभवत्। अतः भारतीय दर्शनस्य स्वतंत्रम् अस्तित्वं वर्तते। मुंडकोप निषद ब्रह्म विद्या सर्वविद्याधार्यत्वेन परिगण्यते। स्वब्रह्म विद्यां सर्वविद्या प्रतिष्ठाम् अथर्वाय ज्येष्ठ पुत्राय प्राह। दर्शनेषु कालवच्छिन्नत्वम् आत्मा एव सर्वत्र सर्वकालेषु सर्वव्यापक रूपे विराजमानस्तमस्ति। भारतीय दर्शनानि वैदिक कालाद आरभ्य अद्यावधि अविच्छिन्न रूपेण प्रवहन्ति। परंतु पाश्चात्य दर्शनानां ईस्वीय संवत्सरात् सप्तशताब्दी पूर्व प्रसूतापि धाराकाले काले विच्छेद माप पुनरुद्भूता च। दर्शनेषु विचार स्वातंत्र्यम् आत्मा एव सर्वत्र सर्वकालेषु सर्वव्यापक रूपे विराजमानस्ति। दर्शनेषु भारतीय दर्शनशास्त्रेषु विचार स्वातंत्र्यं प्रतिपदम् उपलभ्यते। विचाराणां खंडनं मंडनं हेत्वम् उपादेयत्वं विरुद्धत्वम् अविरुद्धत्वं च विचार स्वातंत्र्यस्य प्रमाणं वर्तते। व्यापकम् ईक्षणम् सत्यस्य अन्वेषणं दर्शनानां परम लक्ष्यम्। भारतीय दर्शनेषु संकुचित भावना भावः परिलक्ष्यते। अनुभूति मूलकत्वम् भारतीय दर्शनानि स्वानुभूतिजन्यानि विद्यन्ते। दर्शनेषु विवेचन प्राधान्यम
सर्वाणि दर्शनानि स्वाभिष्ठानां सर्वेखां तत्त्वानां विवेचनं प्रमाणामालोके कुर्वन्तु। यद्यपि दर्शनेषु श्रद्धायै अपि स्थानं भवति, किन्तु सा श्रद्धा तर्क प्रमाणोपबृंहिता परितुष्टा परिपुष्टा भवति। दर्शनेषु समाजोत्थापनं भावना। सर्वेषु भारतीय दर्शनेषु समाजस्य संस्कृतेश्च समुत्थापनस्य महती कामना दृश्यते। अनेके दर्शनकाराः समाज सुधारक रूपेण प्रथिताः सन्ति। दर्शनेषु समन्वयक भावनाया संश्लेषणात्मकत्वं च। भारतीय दर्शनेषु समन्वयक भावना प्रमुखा वर्तते। सर्वाणि दर्शनानि एकस्यैव पादपदस्य विविध शाखारूपेण परिगण्यते। तत्र समन्वय च अवलोक्यते। दर्शनेषु विविध विज्ञानानाम् एकत्रावस्थापनस्य समीकरणस्य च प्रयासो निरीक्ष्यते। समस्त वैज्ञानिकस्य ज्ञानस्य योगः भवति दर्शनशास्त्रम्। वस्तुतः भारतीय दर्शनानि न केवलं भारते देशे एव अपितु सम्पूर्ण जगति सादरं प्रतिष्ठां प्राप्तुवन्। एतेषां भारतीय दर्शनानां महत्त्वं बहवः पाश्चात्याः पौरवात्याः विद्वांसः मुक्तकण्ठेन स्वीकुर्वन्तु। इत्थं सर्वाणि दर्शनानि विवेचन प्रधानानि गूढार्थ समालोचन प्रबलानि तर्क प्रमाणोपबृंहितानि शास्त्रमूलकानि आत्म परमात्म तत्व रूप निरूपण परानि दुःखापनोदन साधक निर्देशकानि जीव परमात्म याथाम्य ज्ञान पूर्वक वर्णाश्रम धर्म कर्तव्य निरूपकानि अखिल जगद धितांशु शासन परानि च सन्ति इति।